अथ एकोनत्रिंशोऽध्यायः। हरिः ओम्। समिद्धो अञ्जन्कृतरं मतीनाङ्घृतमग्ने मधुमत्पिन्वमानः वाजिवहन् वाजिनं जातवेदो देवानां पक्षिप्रियमासदस्थम् घृतेनाञ्जन्सम्पदो देवयानन् प्रजानन् वाज्यप्येतु देवान् अनुत्वा सप्ते प्रदिशः सचन्दाग्गुसुवधामस्मै यजमानाय देहि। ईड्यश्चासि वन्द्यश्च भाजिन्नाशुश्चासि मेद्यश्च सप्ते अग्निष्ट्वा देवैर्वसुभिः सजोखाः प्रीतं वह्निं वहतु जातवेदाः स्तीर्णं वरेहिः सुष्टरीमा जुखाणोरुप्रेधु प्रथमानं पृथिव्याम् देवेभिर्जुक्तमदितिः सजोखाः स्योनं कृण्वाना सुविते दधातु एता उवः सुभगा विश्वरूपा विपक्षोभिः श्रयमाणा उदातैः ऋक्वाः सतीः कवखः शुम्भमानद्वारो देवीः सुप्रायणा भवन्तु अन्तरामित्रा वरुणा चरन्ति मुखं जज्ञानामभिसंविधाने उखासावाग्गुसु हिरण्ये सुशिल्पे रेतसि अजोना विहसादयामि प्रथमा वाग्गुसरधिना सुवर्णा देवौ पश्यन्तौ भुवनानि विश्वा अभिप्रयञ्चोदना वाम्मिमाना होताराज्योतिः प्रदिशादिशन्ता आदित्यैर्नो भारती वष्टुजज्ञगु सरस्वती सह रुद्रैर्न आवीत इडोपहूदा वसुभिः सजोखा जज्ञन्नो देवीरमृते हुदत्त त्वष्टाभिरं देवकामं जजानत्वष्टुरर्भाजायत आशुरश्वः त्वष्टेदं विश्वं भुवनं जजान बहोः कर्तारमिह चक्षिहोतः अश्वो घृतेन त्मन्या समक्ध उपदेवां ऋतुषः पाधयेदु वनस्पतिर्देवलोकं प्रजानन्नग्निना हव्यास्वदितानि वक्षद प्रजापतेस्तपसा वावृधानः सद्यो जातो दधिखे जद्दमग्ने स्वाहा कृतेन हविखा पुरोगा जाहि सद्या हविरदन्तु देवाः जदक्रन्दः प्रथमं जायमान उद्यन् समुद्रादुतवा पुरीखाद श्येनस्य पक्षा हरिणस्य बाहु उपस्तुत्यं महि जातन्ते अर्भन्न जमेन दत्तन्त्रित एनमायुनगिन्द्र एनं प्रथमो अध्यतिष्ठद गन्धर्वो अस्य रशनामगृह्णात् सूरादशवं वसवो निरतष्ट असिजमो अस्यादित्यो अर्भन्नसित्रितो गुज्जेन भ्रतेन असि सोमेन समयाभिप्रेक्त आहुस्ते त्रीणि दिवि बन्धनानि त्रीणि त आहुर्दिवि बन्धनानि त्रीण्यप्सु त्रीण्यन्तः समुद्रे उदेवमे वरुणश्छंस्यर्भन्यत्रा त आहुः परमञ्जनित्रम् इमा ते वाजिन्नवमार्जनानीमा शफानाग्गुसनिदुर्निधाना अत्रा ते भद्रारशना अपश्यमृतस्य जा अभिरक्षन्ति गोपाः आत्मानन्ते मनसारादजानामवो दिवा पतयन्तं पतङ्गम् शिरो अपश्यं पथिभिः सुगेभिररेणुभृजे हमानं पतत्री अत्रा ते रूपमुत्तममपश्यन् जिगीखमाणमिख आपदे गोः जदाते मर्तो अनुभोगमान्नडादिग्रसिष्ठ ओखधीरजीगः अनुत्वा रथो अनुमृज्जो अर्भन्ननुगावोऽनुभगः कनीनाम् अनुव्रातासस्तव सख्यमीयुरनुदेवा ममिरे वीर्जन्ते हिरण्यशृङ्गो यो अस्य पादा मनोजवा अवर इन्द्र आसीद देवा ईदस्य हविर्द्यमायन्यो अर्भन्तं प्रथमो अध्यतिष्ठत
ईर्मन्तासः सिलिकमध्यमासः सगुषूरणासो दिव्यासो अत्याः हग्गूसा इव शरेणीशो जतन्ते जदाक्षिखुर्दिव्यमज्ममश्वाः तव शरीरं पतयिष्वर्भन् तव चित्तं भात इव द्रजीमन्न तव शरेङ्गाणि विष्ठिता पुत्रारण्ये खुजर्भुराणा चरन्ति उपप्रागच्छसनं भाज्यर्भादेवद्री च मनसादिध्यानः अजः पुरो नीयते नाभिरस्यानुपश्चात्कवयो जन्तिरेभाः उपप्रागात्परमञ्जत्सदस्थमर्भाम् अच्छापितरं मातरं च अद्यादेवाञ्जुष्टतमो हि गम्या अधा शास्ते दाशुखे वर्जाणि समिद्धो अद्य मनुखो दुरोणे देवो देवान्यजसि जातवेदः आचव्वः मित्रमहश्चिकितवान् त्वं दूतः कविरसि प्रचेताः तनून पात्पधरे तस्य जानन्मध्वासमञ्जन् स्वदयासु जिह्व मन्मानि दीभिरुत जद्नमृन्धन् देवत्रा चक्रेणुज्जद्वरन्नः नराशग्गुसस्य महिमा न मेखामुपस्तोखामजज तस्य जज्ञैः जे सुक्रतवः शुचयो धियन्धाः स्वदन्ति देवा उभयानि हव्या आजुह्वान ईड्यो वन्द्यश्चाह्यज्जग्ने वसुभिः सजोखाः त्वं देवानामसि जह्वहोता स एनन्यक्षीखितो जजीयन्न प्राचीनं बर्हिः प्रदिशा पृथिव्याभ्यस्तोरस्याभृज्यते अग्रे अन्नम् विप्रधते वितरं वरीयो देवेभ्यो अदितयेस्यो नम व्यचस्वतीरुर्भियाभिश्रयन्तां वतिभ्यो न जनयः शुम्भमानाः देवीर्द्वारो बृहतीर्विश्वमिन्वा देवेभ्यो भवत सुप्रायणाः आसुह्वयन्ती जजते उपाके उखासा नक्ता सदतान्नियो नौ दिव्येजो खणे बृहती सुरुक्मे अधिश्रियग्गु शुक्रपिषन्दधाने दैव्या होतारा प्रथमा सुवाचा मिमाना जद्नं मनुखो जजध्यै प्रचोदयन्ता विदधे कुकारु प्राचीनं ज्योतिः प्रदिशा आनो जद्नं भारती तूयमित्विडा मनुष्वदिह चेतयन्ती तिस्रो देवीर्बर्हिरे दग्गुस्यो नग्गु सरस्वती स्वपसः सदन्तो ज इमेद्या वा पृथिवी जनित्रीरूपैरपिग्गु षद्भुवनानि विश्वा तमद्यहोतरिखितो जजीयान् देवन् त्वष्टारमिह चक्षुविद्वन्न उपावसृजत्मन्यासमञ्जन् देवानां पाधरेतु धाहविगुखी वनस्पतिः शमिता देवो अग्नेः स्वदन्तु हव्यं मधुना घृतेन सद्यो जातो व्यमिमीत जज्ञमग्निर्देवानां भवत्पुरोगाः अस्य होतुः प्रादिश्जरेतस्य भाचि स्वाहा कृतगुहविरदन्तु देवाः केतुं कृण्वन्न केतवे पेशो मृजा अपेशसे समुखद्भिरजायथाः जीमूतस्येव भवति प्रतीकं जद्वर्मी जाति समदामुपस्थे अनाविद्यया तन्वा जयत्वग्गु सत्त्वाब्बर्मणो महिमा पिप्रतु धन्वनागा धन्वनाजिञ्जयेम धन्वनातीव्राः समदो जयेम धनुः शत्रोरपकामं कृणोति धन्वना सर्वाः प्रदिशो जयेम वक्ष्यन्ती वेदागनी गन्ति कर्णं प्रियग्गु सखायं परिखस्वजाना जोखे वशिङ्क्ते वितताधिधन्वञ्जा इयग्गु समने पारयन्ति ते आचरन्ति समने वजोघा माते व पुत्रं बिभ्रेतामुपस्थे
अपशत्रून् विद्यताग्गुसंवेदाने आर्त्नी इमे व्यक्पुरन्ति अमित्रान्न बह्वीनां पिता बहुरस्य पुत्रश्चाकृणोति समनावगत्य इखुदिः शङ्काः प्रेतनाश्च सर्वाः पृष्ठे निनद्धो जयति प्रसूताः रथे तिष्ठन्नयदिभाजिनः पुरो यत्र यत्र कामयते सुखारथिः अभीषूणां महिमानं पनायतमनः पश्चादनुयच्छन्ति रश्मयः तीव्रान् घोखान् कृण्वते बृहपाणयोश्वारथेभिः सह वाजयन्तः अवक्रामन्तः प्रपदैरमित्रान् क्षिणन्ति शत्रुं रणपव्ययन्तः रथवाहनगुहवीरस्य नाम चतुरायुधन्निहितमस्य ब्रह्म ततरारथमुपशग्मग्गु सदेम विश्वाहाभ्ययग्गु सुमनस्य मानाः स्वादुखग्गु सदः पितरोभयोधाः कृच्छ्रिश्रितः शक्तिवन्तो गभीराः चित्रसेना इकुबला अमृद्राः सतो वीरा उरवो व्रातसाहाः ब्रह्मणा सह पितरः सौम्या सह शिवेनोद्या वा पृथिवी अनेहसा पूखानः पातु दुरिता धृता वृधो रक्षामाकीर्णो अघशग्गुस ईशत सुपर्णं वस्ते मृगो अस्यादन्तो गोभिः सन्नद्धा पतति प्रसूता जतरा नरः सञ्चभ्यचद्रवन्ति ततरास्मभ्यमिखवः शर्म जग्गुसन्न रेजीते परिवृङ्धिनोष्मा भवतु नस्तनुः सोमो अधिब्रवीतु नोदितिः शर्म जच्छदो आजङ्घन्ति सन्वेखाञ्जघनां उपजिघ्नते अश्वाजनिप्रचेतसोऽश्वान् समत्सुचोदय अहिरिव भोगैः प्रजेति बाहुञ्ज्याया हेतिं परिबाधमानः हस्तग्नो विश्वाभ्युनान् विद्वान् पुमान् पुमाग्गु सम्परिपातु विश्वतः वनस्पते भीड्वङ्गो हि भूया अस्मत्सखा प्रतरणः सुवीरः गोभिः सन्नद्धो असि भीडयस्वास्थाता ते जयतु जेत्वानि दिवः पृथिव्याः प्रजोज उद्भृतं वनस्पतिभ्यः प्रजाभृतगुसहः अपामुज्मानं परिगोभिरावृतमिन्द्रस्य वज्रगुहविखारथञ्जज इन्द्रस्य वज्रो मरुतामनीकं मित्रस्य गर्भो वरुणस्य नाभिः सेमन्नो हव्यदातिञ्जुखाणो देवरथप्रतिहव्याग्रेभाय उपश्वासय पृथिवीमुतदियां पुत्रा ते मनुतां विष्ठितं जगद सदुन्दुभे सजूरिन्द्रेण देवैर्दूराद्दवीयो अपसेधशत्रून् आक्रन्दय बलमोजो न आधानिष्टनिः दुरिता बाधमानः अपप्रोधदुन्दुभे दुच्छुना इद इन्द्रस्य मुष्टिरासिभीडयस्व आमूरज प्रत्यावर्तये माहाकेतुमद्दुन्दुभिर्भावदीति समश्वपर्णाश्चरन्ति नो नरोऽस्माकमिन्द्ररथिनो जयन्तु आग्नेयः कृष्णग्रीवः सारस्वती मेखी बभ्रुः सौम्यः पौष्णः श्यामः क्षितिपृष्ठो बारेहस्पत्यः शिल्पो वैश्वदेव इन्द्रो ऋणो मारुतः कल्माघ ऐन्द्राग्नः सगुहितो धोरामः सावित्रो भारुणः कृष्ण एकशितिपात्पेत्वः अग्नये नीकवते रोहिताञ्जिरनड्वानधो रामौ सावित्रौ पौष्णौ रजतनाभिवैश्वदेवौ पिशङ्गौ तु परौ मारुतः कल्माघ आग्नेयः कृष्णोजः सारस्वती मेखी वारुणः पेत्वः
अग्नये गायतराय त्रिवृते राधन्तरायाष्टाकपाल इन्द्राय त्रैष्टुभाय पञ्चदशाय बारेहतायैकादशकपालो विश्वेभ्यो देवेभ्यो जागतेभ्यः सप्तदशेभ्यो वैरूपेभ्यो द्वादशकपालो मित्रावरुणाभ्यामानुष्टुभाभ्याम् मेकविगूषाभ्यां वैराजाभ्यां पयस्या बृहस्पतये पाङ्क्ताय तृणवाय शाक्वराय चरुः सवित्र औष्णिहाय त्रयस्त्रिगूषाय रैवताय द्वादशकपालः प्राजापत्यश्चरुरदित्यै विष्णुपत्न्यै चरुरग्नये वैश्वानराय द्वादशकपालो नुमत्या अष्टाकपालः। हरि ओम देवसवितः।